ॐ श्री परमात्मने नमः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे त्रयोविंशोऽध्यायः। श्रीशुक उवाच। अथ तस्मात् परतस्त्रयोदशलक्षयोजनान्तरतो यत्तद्विष्णोः परमम् परमभिवदन्ति यत्र ह महाभागवतो ध्रुव औत्तानपादिरग्निन्देनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः स बहुमानम् दक्षिणत क्रियमाण इदानीमपि कल्पजीवीनामाजीव्य उपास्ते तस्येहानुभाव उपवर्णितः। स हि सर्वेषाम् ज्योतिर्गणानाम् ग्रहनक्षत्रादीनामतिमिषेणाव्यक्तरंहसा भगवता कालेन भ्राम्यमाणानाम् स्थाणुरिवाष्टम्भ ईश्वरेण वीत शश्वदवभासते। यथा मेढिस्तम्भ आक्रमणपशव संयोजिता स्त्रिभिस्त्रिभिः सवनैर्यथा स्थानम् मण्डलानि चरन्त्येवम् भगणाग्रहादय एतस्मिन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवमेवावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तम् परिचङ्क्रमन्ति नभसि यथा मेघाः शेनादयो वायुवशाः कर्मसारथय परिवर्तन्ते एवम् ज्योतिर्गणाः प्रकृतिपुरुषसंयोगानुगृहीताः कर्मनिर्मितगतयो भुवि न पतन्ति केचनैतज्ज्योतिरनीकम् शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायामनुवर्णयन्ति यस्य पुच्छाग्रे वाक्शिरस कुण्डलीभूतदेहस्य ध्रुवोपकल्पितस्य लाङ्गूले प्रजापतिरग्निरिन्द्रो धर्म इति पुच्छमूले धाताभिधाता च कट्याम् सप्तर्षयः तस्य दक्षिणावर्तकुण्डलीभूतशरीरस्य यान्युदगयानानि दक्षिणपार्श्वे तु नक्षत्राण्युपकल्पयन्ति दक्षिणायनानि तु सव्ये यथा शिशुमारस्य कुण्डलाभोगसन्निवेशस्य पार्श्वयोरुभयोरप्यवयवाः समसङ्ख्या भवन्ति पृष्ठे त्वजिवीथि आकाशगङ्गाचोदरतः। पुनर्वसु पुष्यौ दक्षिणवामयोः श्रोण्योरार्द्राश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोरभिजिदुत्तराषाढे दक्षिणवामयोर्नासिकयोर्यथा सङ्ख्यम् श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचन योर्धनिष्ठा मूलम् च दक्षिणवामयोः कर्णयोर्मघादिन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्वम् कृषु युञ्जीत तथैव मृगशीर्षादिन्युदगयानानि दक्षिणपार्श्ववम् कृषु प्रातिलोमेन प्रयुञ्जीत शतभिषा ज्येष्ठे स्कन्धयो दक्षिणवामयोर्न्यसेत् उत्तराहनावगस्तिरधराहनौ यमो मुखेषु चाङ्गारक
शनैश्चर उपस्थे बृहस्पति ककुदि वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुशनास्तनयोरश्विनौ बुध प्राणापानयोः राहुर्गले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः। एतदुहैव भगवतो विष्णोः सर्वदेवतामयम् रूपमहरः सन्ध्यायाम् प्रयतो वाग्यतो निरीक्षमाण उपतिष्ठेत। नमो ज्योतिर्लोकाय कालायनाया निमिषाम् पतये महापुरुषायाभिधीमहीति ग्रहरक्षतारामयमाधिदैविकम् पापापहम् मन्त्रकृताम् त्रिकालम् नमास्यत्यस्मरतो वा त्रिकालम् नश्येतत्तत्कालजमाशु पापम्। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् पञ्चमस्कन्धे त्रयोविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः हरये नमः हरये नमः।